प्रातःकाले स्थालिपाकः आसीत्, तस्मात् कारणात् एव भस्ममयमस्ति. भवानपि करोति इति मन्ये. किञ्च अग्निर्न रक्षते. ओहो, परन्तु तत्र कष्टमेव. आम्, किल स्मोक् डिटेक्टर् सर्वमस्ति खलु. अपि च गोमयादिकं न लभ्यते. तदेव तुषः इति. हा हा हा. एतदग्निर्रक्षणार्थम् अस्तु अस्तु. हविस्तु तण्डुलमेव. आपस्तम्भेन तु बहवः पदार्थाः उक्ताः. एवं, परन्तु इदानीं तु सम्प्रदाये औपासनसमये केवलं अधः गोमयं स्थापयित्वा तस्योपरि तुषं स्थापयित्वा अग्नं स्थापयित्वा. अस्तु अस्तु. समित्समारोपणं करोति वा तत्र? न, लौकिकाग्नौ एव. किञ्च तद् न सम्भवति इति शास्त्रस्य मतिः जानामि. ममाभिमुखो भव
नमः। पोषयामि नैरुपस्थानं करिष्ये अग्नेन कस्वथारागे अस्मान् विश्वानि देव भगनान् विद्वान् लोभ्यस्मन्ते नमः विधेम अग्नगे नमः मन्त्रहिरं व्याहिरं भक्तिहिरं प्राशन यद्धरिपूर्वं तदस्तु देवादिदेशां विशेषामां विष्णानुस्मरणम्।